दुर्गाय नमः स्वाहा। ओम महाकालिकाय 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 नमः स्वाहा। ओम विष्णवे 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 नमः स्वाहा। ओम हनुमते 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 नमः स्वाहा। ओम भैरवाय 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 नमः स्वाहा। आपके जो भी कुल देवी या देवता है, उनके नाम पे अपने मन में उनका नाम लेके पांच बार आहुति दे दें। ओम ऐं क्लीं श्री चामुंडाय विच्चे स्वाहा। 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 ओम ऐं क्लीं श्री चामुंडाय विच्चे।